चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। वयम् अस्माकम् अन्तिमवर्गे विषयः आसीत् अष्टपदार्थीरूपं शब्दस्य व्याकरणशास्त्रस्य पदार्थस्वरूपं तत्र वर्णनं चलति स्म, विवरणं चलति स्म। तत्र अष्टपदार्थेषु शब्दद्वयं, शब्दस्य प्रकारद्वयम्, अर्थस्य प्रकारद्वयं, तदनन्तरं पुनः तयोः सम्बन्धः तस्यापि प्रकारद्वयं, तदनन्तरं प्रयोजनं तत्रापि प्रयोजनद्वयम् इति विवरणमासीत्। अपूद्धारपदार्थाये ये च अर्थाः स्थितलक्षणाः अन्वाख्येयाश्च ये शब्दाः ये चापि प्रतिपादकाः कार्यकारणभावेन योग्यभावेन च स्थिताः धर्मे च प्रत्यये चाङ्गं सम्बन्धाः साध्वसाधुषु इति प्रतिपादितम्। तत्र वयम् अहमेकवारं पुनस्मरणं करोमि, पुनस्मरणं कृत्वा वयम् अग्रे गच्छामः। तत्र पूर्वमुक्तं तत्र अन्वयप्रकारः प्रतिपादितः साधु साधुषु असाधुषु, तदेव साध्वसाधुषु शब्देषु तत्र शब्दद्वयं ये अन्वाख्येयाः ये च प्रतिपादकाः। अन्वाख्येयाः इत्युक्ते यत् प्रकृतिते रूपेण तद् भिन्नं कर्तुं शक्नोति अथवा कर्तृकर्मरूपेण अन्वाख्यानं कर्तुं शक्नोति, ते शब्दाः अन्वाख्येयाः इति अस्माभिः तत्र चर्चितम्। अर्थात् यदा उदाहरणाय वयं पश्यामः चेत्, यदा उदाहरणं पचता अस्ति, पचधातु तस्य शप्पु भवति, तस्य ति भवति, तर्हि पचति इति भवति। तर्हि वयं तत्र भिन्नं भिन्नं कर्तुं दर्शयितुं शक्नुमः, तदेव अन्वाख्येयाः इत्युच्यन्ते। तत्र पुनः एतदपि उक्तम् अन्वाख्येयाः इति। तत्र पुनः अहं तदपरमपि उदाहरणम् उक्तवान्। रामः पाठशालां गच्छति, तत्र रामः इति कर्ता, पाठशाला इति कर्म, तदनन्तरं पुनः अत्र किं गच्छति इति क्रियापदम् इति एवं वयं विभज्य दर्शयितुं शक्नुमः। अन्वाख्येयाः इति वदन्ति। अन्वाख्येयाः इति तस्य प्रयोगः तत्र कृतः। अन्वाख्येयाः इत्युक्ते तत्र किं वदामि अहं तस्य प्रकृतिप्रत्ययभेदेन वा अथवा वाक्ये कर्तृकर्म रूपेण पदवाक्यरूपाः इति मुख्यतः तस्य अर्थः। प्रकृतिप्रत्ययस्य तु भिन्नः प्रतिपादकाः इति भवन्ति, प्रतिपादकाः इति भवन्ति। अन्वाख्येयाः शब्दाः, अन्वाख्येयाः शब्दाः इत्युक्ते प्रकृति प्रत्यय पदवाक्यरूपाः इति मुख्यतः वयं स्वीकुर्मः। पदवाक्यरूपाः शब्दाः इति अन्वाख्येयाः कर्तृकर्म क्रियाद्वारा। प्रतिपादकाः शब्दाः इत्युक्ते नाम पदज्ञानं भवति। पदज्ञानस्य आधारः नाम प्रकृतिप्रत्ययज्ञानं भवति। प्रकृतिप्रत्ययज्ञानेन पदज्ञानं भवति। तर्हि प्रत्ययानां कार्यं किमस्ति? प्रत्ययाः पदज्ञानं प्रतिपादयति। प्रत्ययाः किं कुर्वन्ति? पदज्ञानं प्रतिपादयति। एवं प्रत्ययाः पदज्ञानं प्रतिपादयति इति कृत्वा ते प्रतिपादकाः। तर्हि प्रतिपादकाः इत्युक्ते प्रकृतिप्रत्ययाः इत्यर्थः। तर्हि एवं शब्दाः द्विविधाः।
के सन्ति? एकं तु पदवाक्यरूपेण शब्दाः, अपरं तु किमस्ति? प्रकृतिप्रत्ययरूपाः। तेन प्रकृतिप्रत्ययरूपाः इति किमर्थं प्रतिपादः? ते प्रत्ययाः एव प्रतिपाद्य यच्छन्ति। कथं? पदज्ञानं तः भवति। पदज्ञानं प्रकृतिप्रत्ययद्वारा एव भवति। यदा वयं रामः इत्युच्यते, रामः रामशब्दः, तत्र विसर्गः, तस्य विसर्गस्य सुप्रत्ययः, एकवचनं, पुल्लिङ्ग इत्यादि अर्थबोधः भवति, पदज्ञानं भवति। तेन कारणेन प्रकृतिप्रत्ययाः सर्वदा के प्रतिपादकाः भवन्ति। सो अन्वाख्येयाः प्रतिपादकाः इति शब्दाः विविधाः। तदनन्तरं वयं पूर्वम् अग्रे गतवन्तः, अर्थः अपि एवमेवं द्विविधं भवति। तत्र एकमस्ति अपोद्धारपदार्थाः इति उक्तम्। अपोद्धारपदार्थाः इत्युक्ते तस्मिन् विषयेपि एवं तत्र यदा यदा ये अर्थः यदा यदा वयम् इदानीं वयं वदामः पचति इति वयं वदामः। पचति इति वदति चेत् तत्र वस्तुतः कथमस्ति? तद् मिलित्वा भवति अर्थः तस्य पचति इत्यस्य। परन्तु वयं तस्य भिन्नमपि कर्तुं शक्नुमः। पच धातु तदनन्तरं ति प्रत्ययः इति वयं विभज्य वयं वदामः। तर्हि पचति इत्यस्य पाकं करोति इत्यर्थः भवति। पचति इत्यस्य कः अर्थः भवति? पाकं करोति इति किं भवति? अर्थस्य किं कुर्मः वयं? तत्र अर्थस्य विश्लेषणं कर्तुं शक्नुमः। तत्र अर्थस्य विश्लेषणमस्ति खलु। भूषणसारं स्मरतु एकवारं। भूषणसारे अस्ति पचति इत्युक्ते पाकं करोति इति अर्थस्य विश्लेषणं भवति। तर्हि अर्थस्य विश्लेषणं भवति चेत् तत्र यदा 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 वाक्यमस्ति, वाक्यं कथं भवति? पदानां समूहः भवति वाक्यं। पदानां समूहः वाक्यं भवति। तर्हि तत्र पदानां समूहः वाक्यं। तस्मिन् वाक्ये वयं किं कर्तुं शक्नुमः? पदार्थानां विश्लेषणं कर्तुं शक्नुमः। पदार्थानां विश्लेषणं कर्तुं शक्नुमः। एवं प्रकृतेः प्रत्ययस्य च अर्थविश्लेषणमपि कर्तुं शक्नुमः। अर्थात् वाक्ये पदानां विश्लेषणं कर्तुं शक्नुमः। पदे प्रकृतिप्रत्ययोः अर्थविश्लेषणमपि वयं कर्तुं शक्नुमः। तेन कारणेन पदस्य अथवा प्रकृतिप्रत्ययोः अर्थः यः भवति सः वस्तुतः किमस्ति? अपोद्धारपदार्थः इत्युच्यते। प्रकृतेः अर्थः, प्रत्ययस्य अर्थः अथवा पदस्य अर्थः, एते सर्वे वस्तुतः किं भवन्ति? अपोद्धारपदार्थाः इति भवन्ति। अपोद्धारपदार्थाः इति तेषां नाम। तर्हि पदस्य अर्थः अपि अपोद्धारपदार्थः भवति। प्रकृतिप्रत्ययोः अर्थः अपि अपोद्धारपदार्थः भवति। सर्वम् अर्थस्य एकः प्रकारः अपोद्धारपदार्थः। तदनन्तरं स्थितलक्षणाः इति अस्ति। स्थितलक्षणाः इत्युक्ते कः अर्थः? येषाम् अर्थस्य नाशः न भवति। अर्थात् तत् किं भवति? कदापि नष्टं न भवति इति। अर्थात् तत्र यदा वयं पश्यामः, पदस्य अर्थज्ञानाय किं किम् आवश्यकं? प्रकृतेः अर्थज्ञानस्य अपि आवश्यकता अस्ति, प्रत्ययस्य अर्थज्ञानस्य अपि आवश्यकता अस्ति पदज्ञानाय। अर्थात् एते पदस्य प्रकृतेः अर्थज्ञानं, प्रत्ययस्य अर्थज्ञानं च पदज्ञानस्य उपायः। अर्थात् पदज्ञानस्य उपायः भवति। पदज्ञानस्य पदार्थज्ञानस्य उपायः नाम प्रकृतेः अर्थज्ञानम् अथवा प्रत्ययस्य अर्थज्ञानमपि उपायः अस्ति। प्रकृति प्रत्ययार्थः मिलित्वा किं भवति? तत्र पदार्थः भवति। प्रकृति अर्थः, प्रत्ययार्थः, एतद्द्वयं मिलित्वा किं भवति? पदार्थः भवति। पदार्थः यत्र भवति तदा किं भवति? प्रकृतेः प्रत्ययस्य च भिन्न भिन्न अर्थः निर्गतः भवति। यदा एकवारं
प्रकृत्यर्थः प्रत्ययार्थः च यदा मिलित्वा पदार्थरूपेण परिवर्तते, पदार्थः भवति, तस्मिन् सन्दर्भे किं भवति? प्रकृतेः अर्थः अनन्तरं प्रत्ययार्थः च अप्रत्यक्षः भवति, तद् निर्गतः भवति। पुनः किं भवति? पदार्थः भवति। एवमेवं पदार्थः मिलित्वा वाक्यार्थः भवति। यदा वाक्यार्थः भवति तदा किं भवति? पदार्थाः निर्गताः भवति। पुनः इण्डिविजुवल् एकवारं वाक्यार्थबोधः भवति तर्हि पुनः वयं पदार्थविषये न चिन्तयामः। कदापर्यन्तं पदार्थस्य ज्ञानं भवति, चिन्तनं भवति, यावद् वाक्यार्थबोधनं भवति तावत्पर्यन्तम्। एकवारं वाक्यार्थज्ञानं भवति तदा पुनः पदार्थज्ञानं न भवति, आवश्यकता नास्ति, तन्निर्गतः भवति, अप्रत्यक्षः भवन्ति। पदार्थज्ञानं पदार्थाः अप्रत्यक्षाः भवन्ति। तेन किं भवति? पदार्थान् अपेक्ष्य वाक्यार्थः स्थितलक्षणाः ज्ञातम्। अतः तस्य लक्षणं स्थितमस्ति। तर्हि तत्र किं भवति? पदार्थ अपेक्षया वाक्यार्थः स्थितलक्षणः इति अर्थात् स्थितं भवति, तद् सर्वदा तिष्ठति इत्यर्थः। वाक्यार्थः सर्वदा तिष्ठति इत्यर्थः। सो क्रमं पश्यतु। पदज्ञानाय पदार्थज्ञानाय किं किम् आवश्यकं? प्रत्ययार्थः अनन्तरं प्रकृत्यर्थः। एकवारं पदार्थज्ञाने सम्भवति सति किं भवति? प्रकृतिप्रत्ययार्थाः अप्रत्यक्षाः भवन्ति, पुनः पदार्थज्ञानं भवति। एवमेव पदार्थज्ञानं मिलित्वा तत्र यदा वाक्यार्थज्ञानं भवति तर्हि तत्र किं भवति? तत्र पदार्थज्ञानम् अथवा पदार्थाः अप्रत्यक्षाः भवन्ति, पुनः पदार्थस्य एतत् न भवति, एतद् प्राधान्यं न भवति। सो वाक्यार्थः कारण तस्य नाशः न भवति, तत् सर्वदा तिष्ठति, पुनः तद् पुनः प्रत्यक्षं न भवति इति आशयः। तर्हि एवम् अबोद्धारपदार्थाः इति अर्थाः स्थितलक्षणाः इत्यपि अर्थाः भवन्ति। तर्हि किं किम् उक्तम् इदानीम् अस्माभिः? शब्दाः अन्वाख्येयाः, प्रतिपादकाः, अनन्तरम् अर्थाः प्रकृतिप्रत्ययार्थाः अबोद्धारपदार्थाः, अनन्तरं स्थितलक्षणाः अर्थाः इति अर्थाः द्विविधम्। तेन तयोः सम्बन्धः कथं भवति इत्युक्तं तत्र कार्यकारणभावेन अनन्तरं योग्यभावेन। तदपि एकवारं वयं स्मृत्वा वयम् अग्रे गच्छामः। तदपि अहं तस्मिन् दिने एकवारम् उक्तवान्। शब्दस्य अर्थस्य च कश्चन सम्बन्धः, सः सम्बन्धः कार्यकारणसम्बन्धः। कार्यकारणसम्बन्धः किं कार्यं किं कारणम् इति न, तद् शब्दोऽपि कार्यं कारणं च भवति, तत्र अर्थोऽपि कार्यकारणं च भवति, सन्दर्भानुसारं भवति, तद् प्रकरणानुसारं भवति। तदेव तेन कारणेन द्वयमपि शब्दः अर्थः च किं भवति? शब्दः अपि कार्यमपि भवितुमर्हति, कारणमपि भवितुमर्हति, अर्थोऽपि कार्यमपि भवितुमर्हति, कारणमपि भवितुमर्हति। तद् प्रकरणानुसारं तत्र भवति, प्रकरणानुसारं तद् द्रष्टव्यं भवति इत्यर्थः। अत्र एवं भवति, तस्य एवं वक्तुं न शक्नुमः किम् एतत् प्रकृतिः अस्ति, एतत् कार्यमस्ति, एतत् कारणमस्ति। यथा शब्दः कार्यम्, अर्थः कारणम्, अथवा अर्थः कार्यं, शब्दः कारणम् इति वयं वक्तुं न शक्नुमः। तद् किमर्थम् इत्युक्ते तत्र एवमस्ति, यदा यः कोऽपि वा शब्दस्य प्रयोगं करोति, कोऽपि वा भवति एक्स् ओर् वै, शब्दस्य प्रयोगं यः करोति तस्य कृते किमस्ति? तत्र तस्य दृष्ट्या शब्दप्रयोगः कार्यं भवति, तस्य शब्दः कार्यं भवति, अर्थः कारणं भवति। तस्य मनसि किञ्चित् अर्थः अस्ति, तम् अर्थं प्रकटयितुं सः किं करोति? शब्दस्य प्रयोगं करोति। अर्थात् यः प्रयोक्ता अस्ति शब्दस्य,
तस्य दृष्ट्या अर्थः कारणं शब्दः कार्यं प्रयोक्तुः दृष्ट्या, परन्तु श्रोतुः दृष्ट्या भिन्नं भवति। श्रोतुः दृष्ट्या किं भवति? अर्थावगमनं भवति। अर्थावगमनं भवति चेत् तत्र किं भवति? अर्थः कार्यं भवति। तस्य अर्थावबोधनाय शब्दः कारणं भवति। पश्यतु, यदा प्रयोक्तुः दृष्ट्या किं भवति? शब्दः कार्यम्, अर्थः कारणम्। श्रोतुः दृष्ट्या अर्थः कार्यं, शब्दः कारणं। कारण सः शब्दं शृणोति तदा अर्थावगमनं भवति। तर्हि अर्थावगमनस्य कारणं किमस्ति इदानीं? शब्दः। तर्हि शब्दः कारणमस्ति चेत् अर्थः किमस्ति? कार्यम्। शब्दः कारणमस्ति चेत् अर्थः कार्यम्, अर्थः कारणमस्ति चेत् शब्दः कार्यम्। तर्हि उभयदापि शब्दः कार्यमपि भवितुमर्हति, कारणमपि भवितुमर्हति। अर्थः अपि कार्यमपि भवितुमर्हति, कारणमपि भवितुमर्हति। तर्हि शब्दार्थयोः कार्यकारणसम्बन्धः इति एकः कश्चन सम्बन्धः, इति एकविधः सम्बन्धः। द्वितीयः सम्बन्धः नाम योग्यता इति अस्ति। योग्यता, तत्र योग्यरूपेणापि सम्बन्धः अस्ति, तस्य योग्यभावेनापि सम्बन्धः अस्ति। किमस्ति? तत्र सामान्यतः शब्दानां किमस्ति? अर्थावबोधनाय सामर्थ्यम् अस्ति। शब्दानाम् अर्थावबोधनसामर्थ्यं तु अस्ति। वयं जानीमः, सर्वेषां शब्दानाम् अर्थावबोधनसामर्थ्यम् अस्ति। तत्रापि विशेषतया पश्यतु, यदा उदाहरणम्, अस्माकं सर्वेषाम् इन्द्रियाणां किमस्ति? विषयावबोधनसामर्थ्यम् अस्ति। सर्वेषाम् अवयवानाम् अस्ति। सत्यं खलु? अस्माकं यदा सर्व इन्द्रियाणाम् अस्ति, यदा भवन्तः नेत्राभ्यां पश्यति, नेत्रे किञ्चित् यदा किञ्चित् मरीचिकाचूर्णं पतति इति चिन्तयतु, तर्हि भवन्तः किं भवति? कटु अपि अवगन्तुं शक्नोति। तत्र वस्तुतः कटु अवगमनम् इति वस्तुतः जिह्वायाः धर्मः। यदा भवतां शरीरे मरीचिकाचूर्णं भवति पतितं, तर्हि त्वक् तद् अवगच्छति, तत्र किं मरीचिकाचूर्णं पतितम् इति तत्र अवगच्छति। तर्हि सर्वेषाम् इन्द्रियाणां विषयावबोधनसामर्थ्यम् अस्ति, परन्तु केषाञ्चन इन्द्रियाणां केषाञ्चन विशेषविषयाणाम् अवबोधनसामर्थ्यम् अस्ति। सर्वेषां शब्दानां सर्वेषाम् इन्द्रियाणां सर्वविषयावबोधनसामर्थ्यमपि ईषन्मात्रम् अस्ति। तथापि खलु परन्तु विषयावबोधनसामर्थ्यं विशेष इन्द्रियाणां भवति। तन्नाम चक्षुरिन्द्रियस्य वस्तुदर्शनं, तत्र दर्शनम् इति। एवमेव श्रोत्रेन्द्रियस्य श्रवणम् इति। एवमेव त्वगिन्द्रियस्य स्पर्शनम् इति काचित् विशेषयोग्यता भवति। चक्षुरिन्द्रियेण स्पर्शोऽपि वा भवतु, त्वगिन्द्रियेण प्रत्यक्षदर्शनं वा न भवति। किमर्थम् इत्युक्ते तस्य इन्द्रियस्य तादृशविषयग्रहणे सामर्थ्यं नास्ति अथवा योग्यता नास्ति। तर्हि एकैकस्य इन्द्रियस्य एकैकस्य विषयस्य अवबोधनाय सामर्थ्यमस्ति, योग्यता अस्ति। एवमेव अत्रापि एवमस्ति। शब्दविशेषाणाम् अर्थविशेषबोधनाय काचित् विशेषा योग्यता अस्ति। वयम् उदाहरणं वदामः। यदा वयं पश्यतु, वयम् एवमेव ध्वनिम् उत्पादयामः, तेनापि किञ्चित् अर्थावबोधः भवत्येव। यदा कोऽपि इति करोति, इति कृतवान्, ओ इति कृतवान्, तर्हि एतादृश उच्चारणेन कदाचित् भावाविष्कारः भवत्येव।
भावाविष्कारः कदाचित् भवति, परन्तु तत्र विशेष अर्थावबोधः इति तु न भवति, तत्तु शब्दैः एव भवति। यदा यदा घटः इति वयं वदामः चेदेव घटत्वस्य अवगमनं भवति। कुत्रचित् वयं जस्ट लैंग्वेज इति वयं वदामः, आङ्ग्लभाषया वा भवतु, किञ्चित् वोवल्स् उच्चारणेन यदा वयं प्रश्नान् पृच्छामः, जनाः उत्तरं आ ओ इ इत्यादि शब्द वर्णोच्चारणेन अपि उत्तराणि वदन्ति, अर्थावगमनं भवति न भवति इति न, परन्तु विशेष अर्थबोधाय विशेष शब्दानामेव योग्यता अस्ति, अन्य शब्दानां न भवति। घटस्य घटशब्दः एव आवश्यकः, पटस्य पटशब्दः एव आवश्यकः। तर्हि सा काचित् योग्यता अस्ति खलु, सा योग्यता सम्बन्धः पदपदार्थयोः। तर्हि पदपदार्थयोः तादृशः यदा इन्द्रियाणां विषयावगमनाय तथा शब्दानाम् अर्थावबोधाय किं भवति, योग्यतारूपः कश्चन सम्बन्धः भवति इति द्वितीयः सम्बन्धः। तर्हि इदानीं तस्य षड् रूपाणि मया प्रतिपादितानि। के विषयाः आगताः? अन्वाकेयाः प्रतिपादकाः शब्दाः, अपोद्धारपदार्थाः स्थितलक्षणाः अर्थाः, कार्यकारणभावः योग्यभावः इति सम्बन्धः। अर्थात् षड् यदा व्याकरणशरीरम् इति वयं वदामः, व्याकरणशरीरस्य शास्त्रशरीरस्य किं वदामः वयं, शास्त्रशरीरस्य षड् विषयाणाम् इदानीमहं विवरणं कृतवान्। तत्र